नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। मुम्बै नगरस्य नवी मुम्बै द्वितीयविमानपत्तनस्थानात् एप्रिल् मासात् आरभ्य अधिकविमानसेवनानि आरब्धुं विमानपत्तनसङ्घः निश्चिगाय 22 प्रतिदिनसेवनात् 8 यात्रासेवनेषु प्रवेष्टुमेव पद्धतिः। आहत्य प्रतिवारं 92 यात्रासेवनानि भवेयुः। केरळराज्यं प्रति कण्णूर् अनन्तपुरी नगरयोः 2 सेवने भवितारौ। 36 नूतन आभ्यन्तरसेवनानि अपि एप्रिल् मासात् प्रभृति आरभन्ते। अधुना देल्ही, बेङ्गलूर्, गोवा, कल्कट्टा, हैदराबाद्, कोच्चिन्, लक्नौ, वाराणसी विमानपत्तनेषु सेवनानि सन्ति। आकाश एयर, इंडिगो, एयर इंडिया संघाः एव यात्रासेवनानि निर्वहन्ति। हॉर्मुस् जलमार्गद्वारा सञ्चरन्तीनां नौकानां कृते करं गृहीतुम् इरान् राष्ट्राधिकृताः शौल्किकगृहं प्रारभत। उभयोः मार्गयोः प्रस्थिते 2 नौके इरान् नौनिस्थान अधिकृतेभ्यः करम् अदात् इति नौका गतागतज्ञानदायी लोयिड्स् लिस्ट् इति संघः निर्णयं कृतवान्। हॉर्मुस् सागरमध्यमार्गे एव साधारणरीत्या नौकानां गमनागमनानि। अधुना युद्धपश्चात्तले लडाख् द्वीपसमीपे एव नौकाः चलन्ति। इरान् राष्ट्रस्य अधीने वर्तमानायाम् अस्यां रथ्यायामेव इरान् नौनिस्थान अधिकृताः कराणि स्वीकुर्वन्ति। सुरक्षितरीत्या गमनार्थम् अभिलषन्तः नौकाधिकृताः वस्तूनां विवरणानि, लक्ष्यस्थानानि, कर्मकराणां संख्याः च इरान् अधिकृतेभ्यः दातव्यानि। अतः परम् अनुमतिपत्रं संरक्षणं च ददाति। डॉलर् विरुद्ध्य चैनीस् नाणके युवान् इति करेन्सी द्वारा एव धनसमाहरणं करिष्यति इति अमेरिका राष्ट्रस्य भीषणकरं भवति। धन्यवादः।